ॐ शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः। गुरुः साक्षात् परम् ब्रह्म तस्मै श्रीगुरवे नमः। यस्मात् सर्वम् समुत्पन्नम् चराचरमिदम् जगत्। इदम् नमो नटेशाय तस्मै कारुण्यमूर्तये। ॐ कैलासशिखरे रम्ये रत्नसिंहासने स्थितम् शङ्करम् करुणामूर्तिम् प्रणम्य परया मुदा विनजावनता भूत्वा पप्रच्छ परमेश्वरी। भगवन् भव सर्वज्ञ भवतापहराव्यया त्वत्तश्रुतम् महादेव सर्वम् नाम सहस्रकम्। नटेशस्य तु नामानि न श्रुतानि मया प्रभो। असकृत्प्रार्थितोऽपि त्वन्न तत्कथितवानसि। इदानीम् कृपया शम्भो वद वाञ्छाभिपूर्तये। श्रीशिवः साधु साधु महादेवि पृष्ठम् सर्वजगद्धितम्। पुरा नारायणः श्रीमान् लोकरक्षापरायणः। क्षीराब्धौ सुचिरम् कालम् साम्बमूर्तिधरम् शिवम्।